वेलकम। नमस्कार। मैं प्राध्यापक डॉक्टर राजेंद्र देशपांडे आप सब लोगों का इस इंटरेस्टिंग वीडियो में स्वागत करता हूं। वीडियो का नाम है फॉर द थर्ड ईयर बीएमएस स्टूडेंट्स, चरक संहिता चिकित्सा स्थान रीडिंग विथ संधि विग्रह, प्रोजेक्ट बाय माई सेल्फ प्रोफेसर डॉक्टर राजेंद्र देशपांडे, expert in the reading Dr. Yogita Jamdade madam. My dear students of third year BMS, kindly note that Chikitsasthan Charaka Samhita will be interesting when you will understand the Sandhi Vigraha, by which you can understand the meaning of those particular subjects very easily and very confidently. That's why this project has been taken, Charaka Samhita reading with Sandhi Vigraha, and the script is in front of you. That is most important. So you can concentrate on the script and try to understand Sandhi Vigraha. So let us start the Sandhi Vigraha. Myself, Dr. Yogita Jamdade, would like to welcome you in audio session of Charak Samhita reading with Sandhi Vigraha. As always, we state that Charakastu Chikitsite means Charak Samhita is the best book for Ayurvedic treatment. We have already started with Chikitsa Sthana and finished Rasayan Pada, Vajikaran Prathama, Dvitiya and Tritiya Pada. To begin with, I would like to thank Professor Dr. R. Deshpande for all-time encouragement and support for such type of projects. Today is Monday, 27th January 2014. We will start with Vajikarana Pada Chaturtha. Please kindly open Charak Chikitsa Sthana, Adhyay 2, Chaturtha Pada. If you have any doubt or difficulty, contact me on 9922991376. Now we will start Vajikarana Chaturtha Pada. Vajikarana Adhyaye Chaturtha Padaha. Atha Ataha Puman Jat Bala Adikam Vajikarana Padam Vi आख्यास्यामः इति ह स्म आह Bhagavan Atreyaha. The chapter has started with the word Puman Jatabala Adikam. Puman means human being and Jatabala means the sexual strength acquired by different methods mentioned in this chapter. Now from shlok number 3 to 10, the relation between physical strength and sexual power is mentioned. Puman yatha jatabalo yavat ichham striyo vrajet yatha cha apatyavan sadyo bhavet tat upadekshate nahi jatabalaha सर्वे नराः च अपत्य भागिनाः बृहत् शरीरा बलिनः सन्ति नारीषु दुर्बलाः सन्ति च अल्प आशयाः स्त्रीषु बलवन्तो बहुप्रजाः प्रकृत्या च अबलाः सन्ति सन्ति च आमय दुर्बलाः नराः चटकवत् केचित् गजन्ति बहुशः स्त्रियं गजवत् च प्रसिच्यन्ति केचित् न बहुगामिनः कालयोगबलाः केचित् केचित् अभ्यसन ध्रुवाः केचित् प्रयत्नैः व्यज्यन्ते वृषाः केचित् स्वभावतः तस्मात् प्रयोगान वक्षामो दुर्बलानां बलप्रदान सुख उपभोगान बलिनां भूयः च बलवर्धनान पूर्वं शुद्ध शरीराणां निरुहै स अनुवासनैः
बल अपेक्षी प्रयुंजीत शुक्र अपत्य विवर्धनान् घृत तैल रस क्षीर शर्करा मधु संयुताः वस्तयाः संविधातव्याः क्षीर मांस रस आश्ना वृष मांस गुटिका पिष्ट्वा वराह मांसानि दत्वा मरीच सैंधवे कोलवत् गुटिकाः कृत्वा तप्ते सर्पिषि वर्तयेत् वर्तन स्तंभिताः ताः च प्रक्षेप्याः कौक्कुटे रसे घृत आढ्ये गंधपिशुने दधि दाळीम सारिके यथा न भिन्द्यात् गुलिकाः तथा तं साधयेत् रसम् तं पिबन् भक्षयन् ताः च लभते शुक्रम् अक्षयम् मांसानाम् एवम् अन्येषां मेद्यानां कार्येभिषक् गुटिकाः सरसाः तासां प्रयोगः शुक्रवर्धनाः इति वृषा मांस गुटिकाः. Next is about soup of meat of buffalo. माशान अंकुरितान शुद्धान वितुषान स अजडाफलान घृत आढ्ये माहिषरसे दधिदाडीम सारिके प्रक्षिपेत मात्रया युक्तो धान्य जीरक नागरैः भुक्ताः पीताः च सरसाः कुरुते शुक्रम अक्षयम् इति वृषो माहिष रसाः. Next slokes are describing fish recipes. आर्द्राणि मत्स्य मांसानि शफरीहि वा सुभर्जिताः तप्ते सर्पिषि यः खादे स गच्छेत् स्त्रीषु न क्षयम् धृतघृष्टान् रसेच्छागे रोहितान् फलसारिके अनुपीत रसान् स्निग्धान् अपत्यार्थी प्रयोजयेत् इति वृष्य घृत भृष्ट मत्स्य मांसानि कुट्टकं मत्स्य मांसानां हिंगुं सैंधव धान्यकैः युक्तं गोधूम चूर्णेन घृते पूपलिकाः पचेत् माहिचे च रसे मत्स्यान् स्निग्ध अम्ल लवणान् पचेत् रसे च अनुगते मांसं पोथयेत् तत्र च आवपेत् मरीचं जीरकं धान्यम् अल्पं हिंगुं नवं घृतम् माशपूपलिकानां तत् गर्भार्थम् उपकल्पयेत् एतो पूपलिकायोगो ब्रूहणौ बलवर्धनौ हर्ष सौभाग्यदौ पुत्र्यौ परम शुक्र अभिवर्धनौ. Next is about black gram recipe. माश आत्मगुप्ता गोधूम शालिषष्टिक पैष्टिकम शर्कराया विदार्याः च चूर्णम् इक्षुरकस्य च संयोज्य मसृणे क्षीरे घृते पूपलिकाः पचेत् पयः अनुपानाः ताः शीघ्रं कुर्वन्ति वृषतां पराम् इति वृषा माशादि पूपलिकाः. शर्करायाः तुला एका स्यात् एका गव्यस्य सर्पिषः प्रस्थो विदार्याः चूर्णस्य पिप्पल्याः प्रस्थ एव च अर्ध अडकं तुगाक्षीर्याः शौद्रस्य अभिनवस्य च तत्सर्वं
मूर्छितं तिष्ठेत् मार्तिके घृतभाजने मात्राम् अग्निसमां तस्य प्रातः प्रातः प्रयोजयेत् एष वृक्षः परं योगो बल्यो ब्रूहण एव च. नेक्स्ट इज अपत्यकर मेडिकेटेड घी. शतावर्या विदार्याः च तथा माश आत्मगुप्तयोः श्वतमुष्टायाः च निष्क्वाथ अंजलेषु च पृथक् पृथक् साधयित्वा घृतप्रस्थं पयसि अष्टगुणे पुनः शर्करा मधुयुक्तं तत् अपत्यार्थी प्रयोजये इति अपत्यकरं घृतम्. नेक्स्ट इज वृष्यगुटिका. घृतपात्रं शतगुणे विदारी स्वरसे पचेत् सिद्धं पुनः शतगुणे गव्ये पयसि साधयेत्. शर्करायाः तुगाक्षीर्याः क्षौद्रस्य इक्षुरकस्य च पिप्पल्याः स अजडायाः च भागैः पाद अंशिकैः युतं गुलिकाः कारयेत् वैद्यो यथा स्थूलम् उदुम्बरम् तासां प्रयोगात् पुरुषाः कुलिंग इव रुष्यति इति वृष्य गुटिकाः. This gutika is available in market of Arkasha, Satara. Next is aphrodisiac recipe with sugar, candy, ghee, wheat, honey, etc. सीतोपला पलशतं तत् अर्धं नवसर्पिषाः क्षौद्रपादेन संयुक्तं साधयेत् जलपादिकं सान्द्रं गोधूमचूर्णानां पादं स्तीर्णे शिलातले शुचौ श्लष्णे समुत्कीर्य मर्दनेन उपपादयेत्. शुद्धा उत्कारिकाः कार्याः चन्द्रमण्डलसन्निभाः तासां प्रयोगात् गजवत् नारीः सन्दर्पयेत् नराः इति वृष्य उत्कारिका. Next श्लोक is very important. It should be learned by heart. That is about properties of वृष्य द्रव्य. यत् किंचित् मधुरं स्निग्धं जीवनं ब्रूहणं कुरु हर्षणं मनसः च एव सर्वं तत् वृष्यम् उच्यते. Next shloka are describing rules and regulations about sex. द्रव्यैहि एवं विधैहि तस्मात् भावितः प्रमदां व्रजेत्. आत्मवेगेन च उदीर्णः स्त्रीगुणैः च प्रहर्षितः गत्वा स्नात्वा पयः पीत्वा रसं वा अनुशयितना यथा अस्य आप्यायते भूयः शुक्रं च बलम् एव च. यथा मुकुलपुष्पस्य सुगन्धो न उपलभ्यते लभ्यते तत् विकाशात् तु तथा शुक्रं हि देहिनाम्. नरुते वै षोडशात् वर्षात् सप्तत्याः परतो न च आयुष्कामो नरः स्त्रीभिः संयोगं कर्तुम् अर्हति. अतिबालो हि असंपूर्ण सर्वधातुः स्त्रियं व्रजन् उपशुष्येत सहसा तडागम् इव काजलम्. शुष्कं वृक्षं यथा काष्ठं जन्तुदग्धं विचर्जरं स्पृष्टं आशु विशीर्येत तथा वृद्धाः स्त्रियो व्रजन्. Next श्लोक is
also important, that should be again learned by heart. These are causes of Shukrakshaya. Jaraya, Chintaya, Shukram, Vyadhibhihi, Karma Karshanat, Shayam, Gacchati, Anashanat, Strinam, Cha, Ati, Nishevanat. Next shloka are about Shlok number 44 and 45 are about causes of inability to perform the proper sexual activity. Kshayat, Bhayat, Avishambhat, Shokat, Stridosha Darshanat, Narinam, Arasadnyatvat, Avicharat, Asevanat, तृप्तस्य अपि स्त्रियो गन्तुं न शक्तिः उपजायते. देह सत्व बल अपेक्षी हर्षः शक्तिः च हर्षजा. Next shloka are about Ayurvedic physiology of semen ejaculation. Rasa ikshau yatha dadni सर्पीहि तैलम तिले यथा सर्वत्र अनुगतम देहे शुक्रम संस्पर्शने तथा तत् स्त्री पुरुष संयोगे चेष्टा संकल्प पीडनात् शुक्रम प्रच्यवते स्थानात् जलम आर्द्रात् पटात् इव. This two lines of shlok number 48 should be learned by heart. Harshat, Tarshat, Saratvat cha, Paichilyat, Gauravat api. Anupravana Bhavat cha, Drutatvat Marutasya cha. Ashtabhyah ebhyo hetubhyah shukram dehat प्रसिच्यते. चरतो विश्वरूपस्य रूपद्रव्यं यत् उच्यते. Next about properties of Shukra. This shloka is also very important and should be learned by heart. Bahalam madhuram snigdham avisram gurupichilam shuklam बहु चयत शुक्रम फलवत tat असंशयम. Last is about definition of Vajikarana. This shloka also learned by heart. Yena narishu samarthyam vajivat labate naraha vrajet cha abhyadikam yena वाजीकरणम एवतत्. तत्र श्लोको. Charaka has summarized all these subjects. हेतुः योग उपदेशस्य योगा द्वादश च उत्तमाः. यत् पूर्वं मैथुनात् सेव्यं सेव्यं यत् मैथुनात् अनु. यदा न सेव्याः प्रमदाः कृत्स्नाः शुक्रविनिश्चयाः निरुक्तं च इह निर्दिष्टं पुमान् जात बलादिके पुमान् जात बल आदिके इति अग्निवेश कृते तंत्रे चरक प्रतिसंस्कृते चिकित्सा स्थाने वाजीकरण अध्याये पुमान् जात बल आदिको नाम वाजीकरण पाद चतुर्थाः. समाप्तः च अयं द्वितीयो वाजीकरण अध्यायः. So we have finished वाजीकरण chapters.
conclude, in Charak Samhita Chikitsasthan Chaturtha Pada, Charaka has included 12 preparations all together as a Vajikarana. Thank you. We will meet in next session. Thank you very much, madam. My dear friends, today we have completed Charak Chikitsa Sthan, chapter 2, Vajikarana Chaturtha Pad. If anybody is interested to procure this CD of all the chapters, Charak Chikitsa Sthan from 1 to 30, please contact myself, Dr. Professor Rajendra Deshpande. My WhatsApp number is 922-6810-630. 922-6810-630. My dear friends, thank you very much for your kind cooperation and sharing my this video and subscribing my YouTube channel. Thank you very much. I wish you all the best. Please take care. I wish you all the best for studies and exams.